गणपतिथर्वशिष्य चांटिंग ट्वेंटी वन टाइम्स एकवीस आवर्तन मंत्र ओम भद्रम कर्णे शृणुयाम देवा भद्रम पशेम्शीजत्र

तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात। अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमस्म ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परातरा अर्दे दुलसित तारेण रुद्रम एक तत्व मनुस्वूप गकार अकारो मध्यम अनुस्वारा शांत बिन्दुरुत्तररूपं नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री गणपतिदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्तेऽभिबियार्णं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाड्मयस्यं चिन्मयः त्वम् आनन्दमस्वं ब्रह्ममयः त्वं सच्चितानन्दादित्ययोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितम् तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणक ऋषि निशुद्गायत्री गणपति देवता ओम गण गणपत नम एकताय विमे वक्रतुंडा धीमह तो दी प्रचोदया एक चतुस्त पाशमकुशारिण रुद्रम हस्ते हस्तेण मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमयं ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरोम् गणादिपूर्वमुच्चार्य तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शान्तरूपम् बिन्दुरुत्तररूपं नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्री गणपतिदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्तेऽभियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्ते बिबियार्णं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमस्म ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितम् तारेण रुद्रम् एततत्वम् मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शांतरूपम् बिन्दुोत्तररूपम् नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्री छन्दः गणपतीदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्ते बिबियाणं मुषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरधमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् मा पाहि पाहि समन्तात् त्वं वाड्मयस्यं चिन्मयः त्वम् आनन्दमस्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्ययोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धेदुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्रीछन्दः गणपतिदेवता ॐ गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् रुद्रं च वरदं हस्तेऽभियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगियोगिनावरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवद्षिनाता, अवचोद्वातात् अवद्धरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमस्म ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दुरुत्तररूपं नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्री गणपतिदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्ते बिबियार्णं मुषकध्वजं रक्तं लम्बोदरं शुल्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमवशिष्यम अवपश्चातात अवपुरस्तातात अवोत्तरातात अवदक्षिणातात अवचोद्वातात अवधरातात सर्वतोमा पाहि पाहि समन्तात त्वं वाड्मयस्यं चिन्मयः त्वम् आनन्दमस्वं ब्रह्ममयः त्वं सच्चितानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितम् तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणकऋषिः निशुद्दायत्री गणपति देवता ओम गण गणपत नम एंताय विमे वक्रतुंडा धीमह तो दी प्रचोदया एकदुस्त पाशमकुशारिणम रुद्र च वरद हस्ते बिबिण मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्चुतं आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाड्मयसम चिन्मयः त्वं आनंदमयं ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपम् नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतीदेवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्ते बिबियार्णं मुषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् मा पाहि पाहि समन्तात् त्वं वाङ्मयस्सं चिन्मयः तुम आनंदमेश्वर ब्रह्म मया हा, तुम सचिता आनंदादित्यो सी, तुम प्रत्यक्षम ब्रह्मा सी, तुम जगदम तत्वो जायते, सर्वम् जगदम तत्वशिष्ठति, सर्वम् जगदम तवीलये लयमेशिति सर्वम् जगदम तवी प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितम् तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणक ऋषि निशुद्दायत्री गणपति देवता ओम गण गणपत नम एकताय विमे तन्नो धीमह प्रचोदयात दी प्रचोदया एकदुस्त पाशमकुशारिण रुद्रं च वरदं हस्तेऽभिबियार्णं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्चुतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वच्नि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतोमा मा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमयं ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शांतरूपं बिन्दुरुत्तररूपम् नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतीदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्तेऽभियाणं मुषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचनि सत्यं वचनि अवत्त्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्य चिन्मयः त्वम् आनंदम् स्वं ब्रह्ममयः त्वम् सचिता आनंदादित्योसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् न्यानमयो विद्यानमयोसि सर्वं जगद्धम् जायते सर्वं जगद्धम् तत्त्वशिष्ठि सर्वं जगद्धम् त्वयि लयमेषिति सर्वं जगद्धम् त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री गणपतिदेवता ॐ गण, गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् रुद्रं च वरदं हस्ते बिबियाणं मुषकध्वजम् रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवम् जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वच्नि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात त्वम वाड्मयस्म चिन्मयः त्वम आनंदमस्म ब्रह्ममयः त्वम सच्चिदानन्दादित्योसी त्वम प्रत्यक्षं ब्रह्मासि त्वम ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितम् तारेण रुद्रम् एततत्वम् मनस्स्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शांतरूपम् बिन्दुोत्तररूपम् नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्री छन्दः गणपतीदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्तेऽभिबियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्य चिन्मयः त्वम् आनन्दमस्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्ययोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्रीछन्दः गणपतिदेवता ॐ ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् रुद्रं च वरदं हस्तेऽभियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगियोगिनावरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमस्म ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपम् नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतीदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्तेऽभिबियाणं मुषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगियोगिनावरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् मा पाहि पाहि समन्तात् त्वं वाड्मयस्यं चिन्मयः त्वं आनन्दमयं ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेशति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गायत्री निशुद्दायत्री गणपति देवता ओम गण गणपत नम एंताय धीमहि तन्नो धीमह प्रचोदयात दी प्रचोदया एकदुस्त पाशमकुशारिण रुद्रं च वरदं हस्तेऽभियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमस्म ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरोम् पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दुरुत्तररूपं नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्रीछन्दः गणपतिदेवता ॐ ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्ते बिबियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् मा पाहि पाहि समन्तात् त्वं वाडमयस्तम चिन्मयः त्वं आनंदमस्म ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वै लयमेशिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य तदनन्तरम् अनुस्वारः परातरा दुलसितम् तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा, शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणक ऋषि निशुद्दायत्री गणपति देवता ओम गण गणपत नम एकताय विमे वक्रतुंडा धीमह तो दी प्रचोदया एकदुस्त पाशमकुशारिण रुद्र च वरद हस्ते मुषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वच्नि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमयं ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सरुम जगदम तवी लय में शिति सरुम जगदम तवी प्रत्येति भूमि रापो नलो नीलो नबहा तुम चतुवारी वाक पदानि तुम गुणत्रयाति तहा तमवस्त्रयाति तहा तुम त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्दे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपम् नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री गणपतिदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्तेऽभियाणं मुषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचनि सत्यं वचनि अवत्त्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्य चिन्मयः त्वम् आनंदम् स्वं ब्रह्ममयः त्वम् सचिता आनंदादित्योसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् न्यानमयो विद्यानमयोसि सर्वं जगद्धम् जायते सर्वं जगद्धम् तत्त्वशिष्ठि सर्वं जगद्धम् त्वयि लयमेषिति सर्वं जगद्धम् त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री गणपतिदेवता ॐ गण, गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् रुद्रं च वरदं हस्ते बिबियार्णं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् आव अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाड्मयस्सम चिन्मयः त्वं आनंदमस्म ब्रह्ममयः त्वं सच्चिदानन्दादित्योसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वशिष्ठति सर्वं जगदं त्वयि लयमेषिति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परातरा अर्दे दुलसित तारेण रुद्रम एक तत्व मनुस्वूप गकार अकारो मध्यम अनुस्वारा शांतूप बिंदुरुत्तर नादसन्धानं सहितासन्दी सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्री छन्दः गणपतीदेवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्ते बिबियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्नि सत्यं वचनि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवद्धरातात् मा पाहि पाहि समन्तात् त्वं वाङ्मयस्य चिन्मयः तुम आनंदमेश्वर ब्रह्म मया हा तुम सचिता आनंदादित्यो सी तुम प्रत्यक्षम ब्रह्मा सी तुम जगदम तत्वो जायते सर्वम् जगदम तत्वशिष्ठि सर्वम् जगदम तवी लयमेशिति मेषिति सर्वम् जगदम तवी प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तम् इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वो स्वरों गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परातरा अर्धे दुलसितं तारेण रुद्रम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणक ऋषि निशुद्दायत्री गणपति देवता ओम गण गणपत नम एंताय धीमहि वक्रतुंडा धीमह प्रचोदयात दी प्रचोदया एकदुस्त पाशमकुशारिण रुद्रं च वरदं हस्तेऽभियाणं मुषकध्वजं रक्तं लम्बोदरं शुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च सृष्टिचादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः फलश्रुति अथर्वशिष्यं योदिते स भूयाय कल्पते सर्विघ्न बाध्यते सर्वतः सुख स पंच महापापा प्रमुच्यते साय धीयानों दिवस पापम नाशयति प्रातधीयानो रात्रि पाप नाशयति साय प्रातः प्रयुजानो अपो बर्वधनों भवति धर्मार्थ काम मोक्षम च विंदती इदम अथर्व शिष्यम शिष्यायन वर्तनात यम यम कामम धीते, तम तमनेन साधयेत अनेन गणपती स वाग्मी भवति चतुर्था मन श्रन जपती स भवति, विद्यावान्वतीथवर्णवाक्यम ब्रह्माद्यावर्णम विद्यात नीति कदाचने यो दुर्वाँकुरे यजति स वैश्रवणोपमोवतीजे यजति स भवति, स भवति, यो मोदक सहस्रेण यजति स वाचित फलम वापनोति यहा य स सर्व लभते स सर्व लभते अष्टो अष्टब्राह्मणान सम्य ग्राह इत्वा सूर्यवर्चस्वी सूर्यग्रहे महानद्या प्रतिमास निग्धो वा जपत्वा वा भवति महाविघ्न प्रमुच्यते महादोषा प्रमुच्यते महापापात प्रमुच्यते स स य एवं वेद शांती मंत्र ओम सहनावतु सहनो भुनक्तु सवी कर्वा वहेेजस्विनावधी तमस्तु मा विद्विषा वहे। ओम भद्रम कर्णी शृणुयाम देवा भद्रं पश्येमाक्षीयजा स्तिरे रंग असंतुष्टु वासम असंंतुष्टुवास स्तनू व्यशेम देंह यदा ओंस्वस्तिन इंद्रो वृद्ध्रवा स्वस्ती स्वस्ति न स्वस्तिन विश्ववेदा स्वस्ति शांति इति श्री गणपति शातिगणपतिथर्वशिष्य समाप्तम्